श्रीस्वधा पितृमोक्षणं स्तोत्रम् ध्यानं कुर्यात् श्वेतवस्त्रां शान्तवदनां शुभां करकमले पितृतर्पणपात्रं स्वर्णदीप्तिं चन्द्रकोटिप्रतिकाशां करुणार्द्रां दयामयी पितृलोकप्रदिपान्तां स्वभा देवीं भजाम्यहम् शिरसे स्वाहा शिखायै वषट् कवचाय हुं नेत्रत्रयाय वौषट् अस्त्राय फट् सभुरु सदा त्वं पितृदेवानां तृप्तिदात्री सनातनी कर्मजाल विनिर्मितां लेखरन्दगरामाय त्वां भक्त्या संप्रपूजये तस्य युद्धविमोचयत्वं संसारार्णवसागरात् अन्नजलेन मन्त्रेण श्रद्धया यः तर्पयेत् तत्सर्वं त्वत्प्रसादेन यः मुक्तिदं भवेत् दीनबन्धो दयामूर्ते पितृलोकप्रदीपिके अज्ञानतमसः छिन्दि प्रकाशं देहि शाश्वतं कर्मबन्धनसंयुक्तान् क्लेशपीडा समन्वितान् त्वत्कृपया विमुञ्चस्व स्वधा देवी नमोऽस्तु ते यत्र कुत्र स्थिताः सर्वे मम पूर्वपितामहा तृप्तिं मोक्षं च लभन्तां त्वत्पादाम्भोजसेवत स्वधानाम्नि श्रुते नित्यं श्राद्धकाले विशेषतः अक्षय्यं फलमाप्नोति भक्तः कुलसमुद्धरः इदं स्तोत्रं पठेत् भक्त्या श्रद्धया पितृपक्षके अमावास्यायां विशेषेण तस्य पितृगतिर्भवेत् त्रिसन्ध्यं यः
लोकं प्रयाति सः पठनात् श्रवणात्